श्रीमद् वाल्मीकिरामायणं युद्धकाण्डम् एकपञ्चाशः सर्गः। तेषां तु तुमुलं शब्दं वानराणां महोजसां नर्दतां राक्षसै सार्धं तदा शुश्राव रावणः। स्निग्धगम्भीरनिर्घोषं श्रुत्वा तं निनदं भृशं सचिवानां ततस्तेषां मध्येव वचनमब्रवीत्। यतासौ सम्प्रहृष्टानां वानराणामुपस्थितः बहूनां सुमहानादो मेघानामिव गर्जतां सुव्यक्तं महती प्रीतिरेतेषां नात्र संशयः। तथा हि विपुलैर्नादै चुक्षुभे लवणार्णवः तौ तु बद्धौ शरैस्तीक्ष्णैर् भ्रातरौ रामलक्ष्मणौ अयं च सुमहान्नादः शङ्कां जनयतीव मे। एवं च वचनं चोक्त्वा मन्त्रिणो राक्षसेश्वरः उवाच गैरृतांस्तत्र समीपपरिवर्तिनः ज्ञायतां तूर्णमेतेषां सर्वेषां च वणौकसां शोककाले समुत्पन्ने हर्षकारणमुत्थितं ततो वास्ते सुसम्भ्रान्ता प्राकारमधिरुह्य च ददृशु पालितां सेनां सुग्रीवेण महात्मना। तौ च मुक्तौ सुघोरेण शरबन्धेन राघवौ समुत्थितौ महाभागौ वेषुतु सर्वराक्षसाः सन्त्रस्तहृदया सर्वे प्राकारादव गृह्यते विवर्णा राक्षसा घोरा राक्षसेन्द्रमुपस्थिताः। तदप्रियं दीनमुखा रावणस्य च राक्षसाः कृत्स्नं निवेदयामासुर्यथावत् यथावद्वाक्यकोविदाः। यौतावीन्द्रजिता युद्धे भ्रातरौ रामलक्ष्मणौ निबद्धौ शरबन्धेन निष्प्रकम्पयुभुजौ कृतौ विमुक्तौ शरबन्धेन दृश्येते तौरणाजिरे पाशानिवरगजौ जित्वा गजेन्द्रसमविक्रमौ। तच्छ्रुत्वा वचनं तेषां राक्षसेन्द्रो महाबलः चिन्तारोषसमाक्रान्तो विवर्णवदनोऽभवत्। घोरैर्दत्तवरैर्बद्धौ शरैराशिविशोपमैः अमोघै सूर्यसङ्काशै प्रमत्येन्द्रजितायुधि तदस्त्रबन्धमासाद्य यदि मुक्तौ रिपु मम संशयस्तमिदं सर्वम् अनुपश्याम्यहं बलम्। निष्फला खलु संवृत्ता शरापावक तेजसः आदत्तं यैस्तु सङ्ग्रामे रिपूणां जीवितं मम। एवमुक्त्वा तु संक्रुद्धो निःश्वसनुरगो यथा अब्रवीद् राक्षसं मध्ये धूम्राक्षं नाम राक्षसं बलेन महता युक्तो राक्षसैर्भिर् य विक्रमः। त्वं वदायाशु निर्याहि रामस्य सह वानरैः। एवमुक्तस्तु धूम्राक्षो राक्षसेन्द्रेण धीमता परिक्रम्य ततः शीघ्रं निर्जगाम नृपालया अभिनिष्क्रम्य तद्वारं बलाध्यक्षमुवाचः त्वरयस्व बलं शीघ्रं किं चिरेण युयुत्सतः। द्रुमाक्षवचनं श्रुत्वा बलाध्यक्षो बलानुगः बलमुद्योजयामास रावणस्याज्ञया भृशं ते बन्धकण्ठवलिनो घोररूपा निशाचराः। विनद्यमाना संहृष्टा धूम्राक्षं पर्यवारयन्
विविधायुधहस्ताश्च शूलमुद्गर मुद्गरपाणयः गदाविपट्टिशैर्दण्डैर् आयसैर्मुसलैरपि परिगैर् बिन्दिपालैश्च भल्लैः पाशैः परश्वगैः निर्ययूयु राक्षसा घोरा नर्दन्तोर्जलदायतां रथैः कवचिनस्त्वन्ये ध्वजैश्च समलङ्कृतैः सुवर्णजालविहितैः अखरैश्च विविधाननैः हयैः परमशीघ्रैश्च गजैश्चैव मदोत्कटैः निर्ययुर्नैरुतव्याघ्रा व्याघ्रा इव दुरासदाः मृगसिंहमुखैर्युक्तं करैः कनकभूषितैः आरुरोहरथं दिव्यं धूम्राक्ष करनिस्वनः स निर्यातो महावीर्यो धूम्राक्षो राक्षसैर्वृतः हसन् वै पश्चिमद्वारा हनुमान्यत्र तिष्ठति रथप्रवरमास्थाय करयुक्तं करस्वनं प्रयान्तं तु महाघोरं राक्षसं भीमदर्शनम् अन्तरिक्षत गता क्रूरा शकुना प्रत्यषेदयन् रथर्षीषे महाभीमो गृध्रश्च निपपातः ध्वजाग्रे ग्रथिताश्चैव निपेतु कृणपाषणाः रुधिराद्रो महाब्जैव कबन्धः पतितो भुवि निखरं चोत्सृजन्नादान् धूम्राक्षस्य निपातितः ववर्ष रुधिरं देव सञ्चचाल च मेदिनि प्रतिलोमं ववौ वायुर्निर्गातसमनिःस्वनः तिमिरौ गृतास्तत्र दिशश्च न चकाशिरे सतूत्पातांस्ततो दृष्ट्वा राक्षसानां भयावहान् प्रादुर्भूतान् सुघोरांश धूम्राक्षो व्यथितो भवत् मुमुहु राक्षसा सर्वे धूम्राक्षस्य पुनःसराः ततः सुभीमो बहुभिर्निशाचरैर्वृतोभि निष्क्रम्य रणोत्सुको बलि ततः सुभीमो बहुभिर्निशाचरैर्वृतोभि निष्क्रम्य रणोत्सुको बलि ददर्शतां राघव बाहुबालितां महौदकल्पां बहुवानरीं च मूम् इत्याश्रे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकपञ्चाशः सर्गः।